ಶಂಕರ ಜಯಂತಿಯ ಶುಭಾಶಯಗಳು ವಾಗ್ದೇವಿ ಭಜನಾ ಮಂಡಳಿಯಿಂದ ಶ್ರೀ ಶಂಕರಾಚಾರ್ಯ ವಿರಚಿತ ಅಚ್ಯುತಾಷ್ಟಕಮವನ್ನು ಪ್ರಸ್ತುತಪಡಿಸ್ತಾ ಇದ್ದೇವೆ ಅಚ್ಯುತಾರಾಯಣ च्युतं केशवं सत्यभा माधवं माधवं श्रीधरं राधिकाराधितं इन्दिरामन्दिरं चेतसा सुन्दरं देवकीनन्दनं नन्दजं सन्धदे विष्णवे जिष्णवे शङ्खिने चक्रिणे रूपिणे वल्लवी वल्लभायार्चितायात्मने कंसवी ध्वंसिने वंशिने ते नमः कृष्णगोविन्दने रामनारायण श्रीपते वासुदेवार्चिता श्रीनिधे राक्षसक्षोभितः शो सीतया शोभितो दण्डकारण्य भो पुण्यता कारणः सेवितो अगस्य ष्टकृद्वेषिणां केशिहाद्वंशिका वादकः ऊतना कोपकः सूरजालगो बालका पातु मां सर्वदा विद्युदो जो द्योतवत् प्रस्फुरद्वाससं प्रावृढं भोगवत् प्रौलसद्विग्रहम् वन्यया ोहिता वारिजाक्षं भजे कुञ्चितै कुन्तलै भाजमानाननं रत्नमौलिं रसत्कुण्डलं गण्डयोः हारके कङ्कणाप्रोज्वलं किङ्किणी मञ्जुलं श्यामलं भजे किङ्किणी मञ्जुलं श्यामलं तं भजे किङ्किणी मञ्जुलं श्यामलं तं भजे